योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः, भगवन्तः रसराजप्रभवः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः, तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारं चैत्रमासे कृष्णपक्षे प्रतिपत्सोमवासरे एतदनुसारम् एप्रिल् मासस्य 14 दिनाङ्के 25-उत्तर-2000तमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपुरस्सरम् अस्माभिः एतस्य सद्ग्रन्थस्य मङ्गलमयी यात्रा विधीयते। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। तर्हि अत्र भगवत्पादाः श्रीमच्छङ्कराचार्याः ध्यानसाधनाप्रकरणे फलश्रुतिं निरूपयन्ति। यदेतस्य प्रकरणस्य का फलश्रुतिः? भारतीय सनातन सद्ग्रन्थानाम् इयम् एका विशेषता वर्तते। कश्चित् ग्रन्थः भवति, किञ्चित् स्तोत्रं भवति, कश्चित् पाठः भवति, किञ्चित् प्रकरणं भवति चेत् तस्य एका फलश्रुतिः भवति। कारणं न केवलं कलियुगस्य जीवः अपितु सर्वेषामपि युगानां ये केचन जीवाः सन्ति, विशेषतः मनुष्याः, फलश्रुतिं विलोक्यैव सत्कर्मणि ते प्रवृत्ताः भवन्ति। एकं लघुस्तोत्रं भवति चेदपि तस्य अन्ते एका फलश्रुतिः भवति। यथा गणेशस्तोत्रं वर्तते, गणपतिस्तोत्रं प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं, तत्रापि अन्ते एका फलश्रुतिः वर्तते। यथा सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् इति 12 ज्योतिर्लिङ्गानां स्तोत्रमस्ति चेदपि अन्ते 7 जन्म कृतं पापं स्मरणेन विनश्यति। तर्हि एका फलश्रुतिः भवति।
कदाचित् कश्चित् जीवः तादृशः भवति यः तां फलश्रुतिं श्रुत्वा विलोक्य पठित्वा ज्ञात्वा कदाचित् सत्कर्मणि प्रवृत्तः भवति। श्रीमद्भागवत महापुराणेपि किमपि चरित्रं चलति, काचित् गीता चलति चेत् तस्यापि एका फलश्रुतिः भवति। यथा कपिलगीता वर्तते श्रीमद्भागवत महापुराणे। कपिलगीता प्रकरणस्य कपिलगीतायाः यदा परिसमाप्तिः भवति चेदपि अन्ते एका फलश्रुतिः तत्र कुत्रचित् एकेन श्लोकेन, कुत्रचित् श्लोकाभ्यां, कुत्रचित् श्लोकैः सा फलश्रुतिः प्रदत्ता वर्तते। य इदमनुशृणोति योऽभिधत्ते कपिलमुनेर्मतमात्मयोगगुह्यम् भगवति कृतदे सुपर्णकेता उपलभते भगवत्पदारविन्दम्। तर्हि कपिलगीतायाः इयम् एका फलश्रुतिः। तस्य तस्य प्रकरणस्य, तस्य तस्य चरित्रस्य एका फलश्रुतिः प्रदत्ता वर्तते। यत् इदं चरित्रम्, इदं प्रकरणम्, इयं गीता पठ्यते चेत् एतस्य किं फलं, का फलश्रुतिः, तद्वदत्र भगवत्पादैरपि पुनरेकवारं ध्यानसाधना प्रकरणे 10 श्लोकाः निरूपिताः, 3 श्लोकैः फलश्रुतिः प्रदत्ता। तत्र एकः श्लोकः अस्माभिः ज्ञातः। इदानीं द्वितीयः। स्वबोधमात्रं परिशुद्धतत्त्वं विज्ञाय संघे नृपवच्च सैन्ये तदाश्रयस्वात्मनि सर्वदा स्थितो विलापय ब्रह्मणि विश्वजातम्। एवं प्रकारेण एकः श्लोकः। आदौ एतस्य श्लोकस्य पदच्छेदः। स्वबोधमात्रं परिशुद्धतत्त्वं विज्ञाय संघे नृपवत् च सैन्ये तत् आश्रयः स्वात्मनि सर्वदा स्थितः विलापय ब्रह्मणि विश्वजातम् इति पदच्छेदः। भगवत्पादाः कथयन्ति वा शास्त्रस्य सद्ग्रन्थस्य यः कोऽपि भागः भवति तस्य भागस्यान्ते या फलश्रुतिः प्रदत्ता भवति सा एवमेव प्रलोभनाय नास्ति। प्रलोभनाय नास्ति। कदाचित् कदाचित् तदा तादृशम् अनुभूयते यद् अयं तु एकः लोभः, इदं तु एकं प्रलोभनं। यत् श्रुत्वा स्तोत्रपाठः भवेत् वा सद्ग्रन्थस्य अध्ययनं भवेत्, सद्ग्रन्थस्य यदिदं प्रकरणमस्ति तस्य स्वाध्यायः भवेत्, तदर्थं कदाचित् एतैः एतत् सर्वं मनुष्यम् आकृष्टुम् आकर्षितुम् एतत् कदाचित् निरूपितं स्यात्। किन्तु तथा नास्ति। फलश्रुतिः एवमेव नागच्छति। सर्वेषामपि प्रकरणानां फलश्रुतिः भिन्ना भिन्ना भवति। कारणं तस्य स्तोत्रस्य श्रवणमात्रेण, पठनमात्रेण तादृशमेव फलं जायते, समुपजायते इति कृत्वा सा फलश्रुतिः तत्र निरूपिता भवति। तर्हि अत्रापि अत्र भगवत्पादैः किं निरूपितं? तर्हि इदमेव निरूपितं यद् एतस्य ध्यानसाधना प्रकरणस्य अध्ययनेन किं भविष्यति? तर्हि उक्तं स्वयं प्रकाशः, स्वबोधमात्रम्। एतस्य प्रकरणस्य अर्थात् ध्यानसाधना प्रकरणस्य मुहुर्मुहुर्पाठेन, श्रवणेन, स्वाध्यायेन किं भविष्यति? स्वबोधमात्रम्। अर्थात् कस्यचित् विषयस्य, कस्यचित् शास्त्रसिद्धान्तस्य स्वयं ज्ञानं भविष्यति। तदर्थं गुरोः उपदेशस्य आवश्यकता न भविष्यति। टीकायुक्तः, भाष्ययुक्तः ग्रन्थः भवति, तस्य आवश्यकता न भविष्यति। स्वबोधमात्रं। बहु उत्तमा इयं फलश्रुतिः वर्तते। एतस्य अध्ययनेन आत्मजन्यं ज्ञानं भवति। आत्मजन्यं ज्ञानम् अर्थात् स्वयं समुद्भूतं भवति ज्ञानं। यदत्र इदमेव कथितं स्यात्, एतस्य कथनस्य इदमेव तात्पर्यं स्यात्, अत्र एतादृशः एव कथनस्य भावः स्यात्
इयम् एका फलश्रुतिः। स्वबोधमात्रम् अर्थात् स्वयं ज्ञानं भविष्यति। वस्तुतः अस्माकम् इयं परम्परा तादृशी वर्तते यत्र गुरुमुखस्य आवश्यकता भवति, किन्तु गुरोः कृपाप्रसादेन कदाचित् कदाचित् तादृशीरपि स्थितिः आगच्छति यद् गुरुः कुत्रचित् केवलं सङ्केतं ददाति, किन्तु सङ्केतं ज्ञात्वापि सः शिष्यः ज्ञातुं शक्नोति यदत्र इदं तात्पर्यं वर्तते, एतस्य सङ्केतस्य मया कः सारः स्वीकर्तव्यः तदपि सः पश्चात् जानाति कालक्रमेण। कदाचित् कदाचित् चिन्तन धिया केवलं चिन्तनेन गुरुः किमपि वदति न वदति किमपि, तथापि केवलं तस्य विषयस्य चिन्तनं कृत्वा स्वशिष्यस्य विचारं कृत्वा तद्ज्ञानं तत्र संक्रमितं करोति। इयमपि परम्परा वर्तते अस्माकं भारतीय अध्यात्ममार्गे। इयं परम्परा अस्ति, ज्ञानमार्गे इयं परम्परा अस्ति। सांकेतिकतया चिन्तनेन ज्ञानं संक्रमितं भवति। अस्माभिः विचार्यते ओ मया सहजं ज्ञानम् एतत् प्राप्तं, तादृशं न भवति, तत्र गुरोः कृपाप्रसादः भवत्येव। तर्हि अत्रापि स्वबोधमात्रम् इति स्वयं प्रकाशं, ज्ञानं स्वयं प्रकाशितं भवति। परिशुद्धतत्त्वम् अर्थात् यत् परिशुद्धम् अर्थात् केवलं शुद्धं तत्त्वं यदस्ति तदेव ज्ञानं प्राप्यते। मिथ्या चर्चा न, लौकिकप्रपञ्चः न, सामान्यः अर्थः न, विशिष्टार्थः, तत्त्वार्थः, प्रतीयमानार्थः, ध्वन्यर्थः, एवं प्रकारेण ये विविधाः अर्थाः सन्ति ते सर्वेपि अर्थाः प्रस्फुटिताः भवन्ति। एतस्य प्रकरणस्य अर्थात् ध्यानसाधना प्रकरणस्य यदि सम्यक् प्रकारेण अध्ययनं क्रियते, पाठः क्रियते, स्वाध्यायः क्रियते चेत् किं भवति? स्वयं प्रकाशं, ज्ञानं स्वयं प्रकाशितं भवति। एकं। द्वितीयं किं? शुद्धं तात्विकं ज्ञानं भवति। अर्थात् अध्यात्मशास्त्रस्य तत्त्वम् अस्ति मोक्षः, अर्थात् मोक्षविषयकं ज्ञानं स्वतः भवति। केन मार्गेण अहं गमिष्यामि चेत् मोक्षलाभः अस्ति इति स्वयमेव अन्तःस्फुरणा भवति। एतस्य एकः तात्पर्यार्थः तादृशोऽपि भवति यद् अनेन प्रकरणेन अन्तःकरणशुद्धं भवति। एवं च अन्तःकरणं शुद्धं भवति चेत् सहजतया सर्वं ज्ञानं भवति। एकं महत्त्वपूर्णं वाक्यं कथयामि, सावधानेन श्रोतव्यं। शास्त्रस्य अध्ययनम् एतस्मात् कारणात् कर्तव्यं येन अन्तःकरणशुद्धिः भवेत्। यदा एकवारम् अन्तःकरणशुद्धिः भवति पश्चात् शास्त्राणां स्वतः एव आविर्भावः भवति, पश्चात् शास्त्राणि न पठनीयानि भवन्ति। भवन्तः कदाचित् न जानन्ति, भारतीयपरम्परायां द्वौ महानुभावौ तादृशौ जातौ यौ कदापि भारतीयसद्ग्रन्थानाम् अध्ययनमेव न कृतवन्तौ। एवं च यदा कदापि ते प्रवचनं कुर्वन्ति चेत् अन्तःस्फुरणया यानि प्रमाणानि यदुदाहरणम् आगच्छति तदेव ते वदन्ति। शास्त्रानुगुणं न वदन्ति, किन्तु यत्किमपि वदन्ति तत् शास्त्रानुगुणमेव भवति। एकोऽपि ग्रन्थः न पठितः। अहं ययोः द्वयोः महानुभावयोः अत्र उल्लेखं करोमि। तौ महानुभावौ कदापि श्रीमद्भगवद्गीतामपि न पठितवन्तः इति न कस्यापि मुखात् श्रुतवन्तः। अर्थात् प्रवचनं न श्रुतं, ग्रन्थाध्ययनं न कृतम्। एकः अस्ति वृन्दावनस्य, इदानीं तु ते सदेहेन न विराजन्ते, किन्तु एकः महानुभावः अस्ति, वृन्दावने आसीत्, स्वामी शरणानन्दजी महाराज, प्रज्ञाचक्षुः। अयं महापुरुषः कदापि कस्यापि महानुभावस्य मुखात् प्रवचनं न श्रुतवान् इति अहं धिया अहं भावेन न श्रुतवान् इति न, अपितु
न श्रुतवान्, किन्तु यदा कदापि यत्र कुत्रापि सः महानुभावः प्रवचनम् अकरोत्, प्रवचने सर्वेपि विषयाः अन्तः प्रस्फुटिताः एव विषयाः आसन्। द्वितीयश्च एकः महानुभावः सञ्जातः, अस्माभिः कदाचित् तस्य नाम श्रुतं स्यात्, किन्तु तस्य विषये किमपि श्रुतं न स्यात्। सः महानुभावः अस्ति जे कृष्णमूर्ति। जे कृष्णमूर्ति महोदयस्य साहित्यमपि पठनीयम्, एवं च स्वामी शरणानन्दजी महाराजस्य अपि साहित्यं पठनीयं। प्रज्ञाचक्षु महापुरुषः स्वामी शरणानन्दजी महाराज, तथापि तेषां ग्रन्थाः कियन्तः सन्ति इति एकवारं भवन्तः ज्ञास्यन्ति चेत् आश्चर्यचकिताः भविष्यन्ति। ओ, अयं महापुरुषः एतावतः ग्रन्थान् लिखितवान्, तादृशः अयं महानुभावः। पुनश्च सर्वमपि शास्त्रसम्मतमेव आगच्छति। तर्हि कया रीत्या एतद् ज्ञानम् आगतं? न भागवतं न पठितं, न भगवद्गीता पठिता, न रामायणं, न महाभारतं, न अष्टावक्रगीता, न उपनिषद्ग्रन्थाः, न प्रस्थानत्रयी, किमपि न पठितं। तर्हि एतद् ज्ञानम् आगतं कुतः? तर्हि अत्र यथा लिखितमस्ति स्वबोधमात्रम्, अर्थात् अन्तश्चेतसि प्रेरणा एव तादृशी भवति, यया प्रेरणया एव सर्वम् आगच्छति। तत्र परमात्मनः कृपाप्रसादस्तु भवत्येव, पूर्वजन्मनः संस्काराः भवन्त्येव, सद्गुरोः अनुग्रहः भवत्येव, किन्तु एकोऽपि ग्रन्थः हस्ते न गृहीतः, तथापि तेन महानुभावेन यत्किमपि उक्तं ते सर्वेपि ग्रन्थाः सञ्जाताः। इयं स्थितिः एवमेव नागच्छति। एकस्य जन्मनः इदं फलं न भवति, बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। कश्चित् ज्ञानी भवति चेत् एकस्य जन्मनः पुण्यं न भवति, बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। भगवान् कथयति, कश्चित् ज्ञानवान् पुरुषः मां प्राप्नोति, किन्तु एकस्य जन्मनः फलेन न, अपितु बहूनां जन्मनां फलेन। केवलं ज्ञानी अस्ति चेत् मां प्राप्नोति इति न, किन्तु ज्ञानेन सह यदि भक्तिः अस्ति चेत् सपदि मां प्राप्नोति, झटिति मां प्राप्नोति, त्वरितं मां प्राप्नोति, द्रुतं मां प्राप्नोति। यथा भगवद्गीतायाम् उक्तं, चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुनः, आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभः, तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते। ज्ञानी अपि भवति, भक्तः अपि भवति चेत् भगवान् कथयति सः मम परमप्रियः भवति। ज्ञानी भवति चेत् प्रियः अस्ति, किन्तु भक्तः अस्ति चेत् परमप्रियः अस्ति। अतः एतैर्ग्रन्थैः अध्ययनं प्राप्य अस्माकं चेतसि न केवलं ज्ञानं प्रस्फुटितं भवेत्, अपितु भगवद्भक्तिः अपि समुत्पन्ना भवेत्। देवर्षि नारदः नारदसूत्रे कथयति, सा परमप्रेमरूपा अमृतस्वरूपा च। भक्ति अर्थात परम प्रेम स्वरूप। तत्र प्रेमणः एका उत्कृष्टा अवस्था भवति, तादृशी स्थितिः भवति यया स्थित्या ज्ञानं स्वतः आगच्छति। अत्र एकः नियमः अस्ति, बहु सामान्यः नियमः, किन्तु उत्तमः नियमः। कः नियमः? यदि मनुष्यस्य जीवने ज्ञानम् अस्ति चेत् कदाचित् भक्तिः आगमिष्यति। यदि परमात्मा कृपां वर्षति चेत् भक्तिः आगमिष्यति। एवं च सः जीवः यदि स्वयं भक्तिमार्गे प्रवृत्तः भवति चेत् भक्तिः आगमिष्यति। किन्तु यदि भक्तिः भविष्यति चेत् ज्ञानं स्वतः आगमिष्यति। पश्चात् ज्ञानस्य उपासना न कर्तव्या भविष्यति, स्वयं ज्ञानम् आगमिष्यति। अतः भक्तेः महत्त्वं, भक्तेः प्राधान्यं वर्तते। पुनश्च सा नवविधा भक्तिः वर्तते। श्रवणं कीर्तनं विष्णु, एकस्मिन् व्याख्याने अस्माभिः तत् पठितमस्ति। भक्तिः आगच्छति चेत् ज्ञानम् आगच्छति इति न, ज्ञानप्रदाता भक्तिप्रदाता स्वयं भगवान् आगच्छति। स्वयं भगवान् आगच्छति, पश्चात् तु का आवश्यकता, किम् अपेक्षितं? केवलं यदि एका भक्तिः अस्माकं चेतसि अस्ति चेत् ज्ञानम् आगच्छति इति तु सामान्यं कथनं। यदि भक्तिः अस्ति चेत् स्वयं विभुवरः आगच्छति, अखिल ब्रह्मांड नायकः आगच्छति, त्रिभुवन सुंदरः आगच्छति। तर्हि तदर्थम् आवश्यकता वर्तते अस्माकं चेतसि भक्तिः भवेत्। तर्हि अत्र द्वितीया फलश्रुतिः प्रदत्ता यत् परिशुद्ध तत्त्वम्,
अर्थात आत्मविषयकं तत्त्वज्ञानम् अन्यत् किमपि न लौकिक उदाहरणानि न जगद्विषयकं ज्ञानं न परिशुद्ध तत्त्वं नाम आत्मविषयकं ज्ञानम् एव भवति विज्ञाय अर्थात ज्ञात्वा संघे अत्र संघे इति सप्तमी एकवचनम् अस्ति किन्तु तस्य अर्थः भवति इदं शरीरं कारणम् एतस्मिन् शरीरे संघः अस्ति समुदायः अस्ति कस्य ज्ञानेन्द्रियाणां कर्मेन्द्रियाणां पंचमहाभूतानां तन्मात्राणाम् अत्र एकः संघः अस्ति एतेषां सर्वेषां मेलनम् अर्थात् शरीरम् अतः संघ शब्दस्य एकः अर्थः भवति शरीरम् श्रीमद्भगवद्गीतायाम् एतदर्थम् अन्यः अपि एकः शब्दः प्रदत्तः वर्तते भूतग्राम भूतग्राम अर्थात पंचमहाभूतानां ग्रामः अस्माभिः विचार्यते तत्र ग्रामः नाम किम् एकं नगरं पुरं किन्तु भूतग्राम अर्थात पंचमहाभूतानां ग्रामः अर्थात शरीरं तर्हि कलेवरं वपुः शरीरं शरीराय बहवः शब्दाः सन्ति किन्तु तेषां सर्वेषाम् अपि शब्दानां तात्पर्यार्थः भिन्नः भिन्नः वर्तते कः महापुरुषः कस्मिन् समये शरीरविषये कं शब्दं प्रयोजयति तदपि एकवारं द्रष्टव्यं भवति पुनः सैन्ये अर्थात सैन्यम् अस्माकं शरीरे अपि एकं सैन्यम् अस्ति सैन्यं नाम समुदायः इन्द्रियाणां समुदायः इन्द्रियग्राम एतादृशोऽपि एकः शब्दः वर्तते इन्द्रियाणां ग्रामः भूतानां ग्रामः एवं प्रकारेण अत्र उक्तं सैन्यम् अत्र सेना अस्ति कारणं तस्याः सेनायाः राजा वा सेनापतिः अस्ति आत्मा तर्हि कदा राजा कदा भवति आत्मा राजा अस्ति राजा कदा भवति यदा प्रजा भवति यदा सेना भवति तर्हि अस्माकं शरीरेपि सेना अस्ति तस्याः सेनायाः नृपः अस्ति पश्चादुक्तं तदाश्रयः अर्थात तादृशस्य तत्त्वपूर्णस्य ज्ञानस्य आश्रयः मनुष्यः स्वजीवने आश्रयं करोति किन्तु कस्य आश्रयः कर्तव्यः तर्हि तत्त्वज्ञानस्य आश्रयः कर्तव्यः सद्ग्रन्थस्य आश्रयः कर्तव्यः महापुरुषस्य आश्रयः कर्तव्यः सेवनीयो महावृक्षः फलच्छाया समन्वितः यदि दैवात् फलं न स्यात् छाया केन निवार्यते एवं प्रकारेण पद्यं सूचयति सेवनीयः महावृक्षः अत्र महावृक्षः नाम महापुरुषः महाग्रन्थः सेवनीयः सामान्य ग्रन्थाः सामान्य जनाः न सेवनीयाः यदि आश्रयः कर्तव्यः अस्ति चेत् अन्याश्रयो न कर्तव्यः कर्तव्यो महदाश्रयः महत्पुरुषः महापुरुषः सेवनीयः महावृक्षः सेवनीयः इदानीं बहु घर्मकालः चलति बहु तापः अस्ति कदाचित् चलित्वा एकस्मात् स्थानात् द्वितीयं स्थानं गम्यते चेत् अस्माभिः वृक्षस्य छायायां स्थीयते किन्तु सः वृक्षः कीदृशः भवति महावृक्षः यस्य वृक्षस्य उपरि फलानि सन्ति वा न सन्ति किन्तु छायां दातुं शक्नोति तादृशस्य वृक्षस्य अस्माभिः आश्रयः क्रियते कदाचित् कश्चित् महापुरुषः महावृक्षः अस्ति कदाचित् फलं न ददाति किन्तु छायां तु ददाति यदि दैवात् फलं न स्यात् छाया केन निवार्यते छायायाः निवारणं कः करिष्यति अर्थात् न कोऽपि करिष्यति छायाश्रयस्तु भविष्यत्येव अतः अत्र उक्तं तद् आश्रयः स्वात्मनि अर्थात स्वचेतसी स्व आभ्यंतर जगति निजांतःकरणे एवं प्रकारेण सर्वदा अनवरतम सततम स्थितः यह मनुष्यः आत्मनि स्थितः स्वस्मिन् स्थितः इति स्वस्थः स्वस्थ शब्दस्य कः अर्थः भवति स्वस्थः नाम निरामयः रोगरहितः इति न यह स्वस्मिन् तिष्ठति निरामयोऽपि भवति रोगरहितोऽपि भवति किन्तु प्रथमः अर्थः भवति स्वस्मिन् तिष्ठति समदोषः समाग्निश्च समधातुमलक्रियः प्रसन्नात्मेन्द्रियमनः स्वस्थ इत्यभिधीयते
स्वस्थशब्दस्य का व्याख्या तर्हि आयुर्वेदे स्वस्थशब्दस्य इयं व्याख्या प्रदत्ता वर्तते। यस्य मनः प्रसन्नं, यस्य आत्मा प्रसन्नः, यस्य बुद्धिः प्रसन्ना, यस्य सर्वाण्यपि इन्द्रियाणि प्रसन्नानि सः स्वस्थः। अर्थात प्रसन्नतायां स्थातुं यः जानाति सः स्वस्थः। स्वस्मिन् तिष्ठति। अस्माभिस्तु प्रायः अन्यस्मिन् स्थीयते। कः किं करोति एतदेव अस्माभिः अवलोक्यते, किन्तु यदा यदा अहं स्वस्मिन् भवामि, निजान्तःकरणे भवामि, आत्मचिन्तने भवामि, मनने भवामि, तदानीम् अहं स्वस्थः। पुराकाले सर्वेपि महानुभावाः स्वस्थाः आसन् इति कृत्वा स्वस्थाः आसन्। पुराकाले सर्वेपि महानुभावाः स्वस्थाः आसन्, तस्य कारणं ते स्वस्थाः आसन्। स्वस्मिन् एव रममाणाः आत्मरामाः आसन्। आत्मनि रममाणाः इति आत्मरामाः, आत्मरामाः। तर्हि एवं प्रकारेण स्वस्मिन् स्थितः विलापय, विलापय अर्थात विलीनं कुरु। तव अस्तित्वं त्वयि एव विलीनं कुरु। यथा अस्माभिः उच्यते अहं त्वयि स्निह्यामि, अहं त्वयि तिष्ठामि, तद्वद् कदाचित् कदाचित् एतदपि वक्तव्यम्, अहं मयि स्निह्यामि, अहं मयि तिष्ठामि। अर्थात अहं स्वात्मानं विलीनं करोमि। विलीनीभूत अर्थात एकान्तावस्था। एकान्त शब्दस्य कः अर्थः भवति? एकः अपि अन्यः जनः अत्र नास्ति इति एकान्तं न। एकस्यापि अन्तः भवति, अत्र कोऽपि नास्ति। अहम् एकः अस्मि इति न, अत्र कोऽपि नास्ति, अहमपि नास्मि। ममापि अस्तित्वं विलीनं भवति इति अत्र विलापय, विलीनं कुरु। कुत्र विलीनं कुरु? ब्रह्मणि, विश्वजातं। कस्मिन् ब्रह्मणि? एकं विशेषणं प्रदत्तम् अत्र। यस्मात् ब्रह्मणः इदं विश्वं जातं तस्मिन् ब्रह्मणि स्वात्मानं विलीनं कुरु। एवं प्रकारेण अत्र भगवत्पादाः कथयन्ति। यदि एतस्य ध्यान साधना प्रकरणस्य त्वया आश्रयः क्रियते चेत् किं भविष्यति? एतत् सर्वं भविष्यति। तव स्थितिः त्वयि भविष्यति, तत्त्वार्थ ज्ञानं भविष्यति, आत्मबोधः स्वतः भविष्यति, ब्रह्मणि तव विलीनीकरणं भविष्यति। अत्र विलीनीकरणं नाम च्वी प्रयोगः। अविलीनं विलीनं करोति इति विलीनीकरोति। तर्हि पूर्वं कदापि मम अस्तित्वं मया अन्यत्र विलीनीकरणं न कृतं, तद् इदानीं भविष्यति। कदा भविष्यति? यदा एतस्य ध्यान साधना प्रकरणस्य स्वाध्यायचिन्तनं मननं च भविष्यति, तदानीम् एतत् सर्वं स्वतः भविष्यति। किमपि करणीयं न भविष्यति। प्रारम्भदशायां कदाचित् किमपि कर्तव्यं भवति। भवन्तः पश्यन्तु, बाल्यावस्थायां बालकः किमपि न करोति तथापि सर्वं प्राप्नोति। वृद्धावस्थायां पुनः यदि तस्य वृद्धस्य गृहे सेवकाः भवन्ति, परिवारजनाः भवन्ति, एवं च सद्भावयुक्ताः भवन्ति चेत् वृद्धाः अपि किमपि न कुर्वन्ति तथापि सर्वं प्राप्नुवन्ति। बालकः अर्थोपार्जनाय न गच्छति कदापि, न लघुशिशुः भवति, दोलायां सुप्तः भवति, कदापि अर्थोपार्जनं कर्तुं न गच्छति, धनोपार्जनं न करोति, तथापि मातुः दुग्धं प्राप्नोति, शयनाय उत्तमां व्यवस्थां प्राप्नोति, उत्तमानि वस्त्राणि प्राप्नोति। यदि क्रीडनकानि अपेक्षन्ते चेत् पुनः तस्मै सर्वं प्रदीयते। अर्थात बालकः किमपि न करोति तथापि सर्वं प्राप्नोति। तद्वदत्र यः ब्रह्मणः यः ध्यानं करोति, यः साधनां करोति, सः स्वतः एव सर्वं प्राप्नोति। पश्चात् तेन यत्नः न कर्तव्यः भवति, प्रयत्नः न कर्तव्यः भवति। अतः अत्र उक्तं यत् इदं सर्वं स्वतः एव प्राप्तं भवति। इदम् एकं सामान्यं कथनम्। इदानीं विशिष्टं कथनं। यथा सैन्यस्य मध्ये राजा भवति, एकं सैन्यं भवति, तर्हि सैन्यस्य कश्चित् एकः राजा भवति। तद्वत् अत्र कार्यकारणसङ्घातरूपेण अत्र इदम् एकं शरीरम् अस्ति। एतस्मिन् शरीरे एकं सैन्यम् अस्ति, तस्य सैन्यस्य कश्चित् एकः राजा अस्ति। सः राजा
राजा द्विविधः भवति। एकः राजा भवति ज्ञानी, द्वितीयः राजा भवति अज्ञानी। राजा अस्ति इत्यस्य अर्थः तादृशः न भवति यदयं ज्ञानी अस्ति। नियमः नास्ति यद् राजा अस्ति इति कृत्वा अयं ज्ञानी अस्ति इति। अज्ञानी राजा अपि भवति, किन्तु अन्तश्चेतसि यः एकः राजा स्थितः अस्ति सः राजा ज्ञानी अस्ति। अर्थात आत्मतत्त्वं यदस्ति तद् ज्ञानपूर्णमस्ति, किन्तु तावत्तु ज्ञानम् अपेक्षितं भवति। यद् मम चेतसि ज्ञानम् अस्ति तस्य तु ज्ञानम् आवश्यकं। तद् ज्ञानं न भविष्यति तावत् कालपर्यन्तम् अन्यत् ज्ञानं तु कथं भविष्यति? न भविष्यति। अतः अत्र उक्तं यदा मनुष्यः विविधेभ्यः कार्येभ्यः मुक्तः भवति पश्चात् ज्ञानं भवति। ज्ञानं कदा भवति? यदा वयं मुक्ताः भवामः। अस्माभिः किं विचार्यते? यदि ज्ञानं प्राप्स्यामः चेत् मुक्ताः भविष्यामः। नियमः कः अस्ति? यदि मुक्ताः भविष्यन्ति चेत् ज्ञानिनः भविष्यन्ति। इदानीम् अस्माभिः प्रातःकाले अन्यानि सर्वाण्यपि कार्याणि संत्यज्य शास्त्रश्रवणाय स्थीयते तर्हि वयं मुक्ताः। विविधैः कार्यकलापैः, विविधाभिः योजनाभिः, विविधाभिः प्रवृत्तिभिः वयं मुक्ताः। मुक्ताः इति कृत्वा वयं ज्ञानान्विताः। एवमेव ज्ञानं नागच्छति, तदर्थं मुक्तिः आवश्यकी, मुक्तिः आवश्यकी। अन्यानि सर्वाण्यपि कार्याणि अस्माभिः न क्रियन्ते। मुक्ताः यदि मुक्ताः भवामः चेत् श्रुत्वा श्रुत्वा ज्ञानं तु स्वतः भविष्यति। ज्ञानोपार्जनं कर्तव्यं नास्ति, ज्ञानं तु स्वतः भवति। किन्तु कदा स्वतः ज्ञानं भवति? यदा वयं मुक्ताः भवामः। अतः अत्र उक्तं यदि कार्येभ्यः मुक्ताः भविष्यन्ति चेत् ज्ञानं भविष्यति। अर्थात् सर्वाण्यपि कार्याणि त्यक्त्वा स्थेयम्, एकान्तावस्थायां स्थेयं, पश्चात् ज्ञानं स्वतः भविष्यति। तदर्थम् इयम् एका दशा, इयम् एका स्थितिः केवलं प्राप्तव्या वर्तते। सा स्थितिः का? तर्हि विविधेभ्यः कार्येभ्यः मुक्तिः। अस्माभिः किं विचार्यते? मम उपरि एतद् दायित्वमस्ति, मम एतद् कार्यमस्ति, यदि अहं न करिष्यामि चेत् कः करिष्यति? एतत् कृत्वा अहम् आगच्छामि, पश्चात् अहं श्रवणाय वा मुक्त्यै विचारं करोमि, पश्चात् अहम् उपविशामि। तावत् कालपर्यन्तम् उपवेष्टुमपि समयः नास्ति। शास्त्राणि कथयन्ति तथा न। त्वं न भविष्यसि चेदपि सर्वाण्यपि कार्याणि भविष्यन्ति। अस्माभिः निखिलोपि भारः अस्मासु स्थाप्यते, स्वयं स्थाप्यते, केनापि न प्रदत्तः, अस्माभिः स्वीकृतः। अहं करिष्यामि चेदेव भविष्यति। अयम् एकः भ्रमः अस्ति। अस्माभिः विचार्यते अहमस्मि इति कृत्वा विवेकचूडामणेः एतस्य ग्रन्थस्य प्रकाशः भविष्यति, एतस्य ग्रन्थस्य ज्ञानविस्तारः भविष्यति। अयं भ्रमः अस्ति, तादृशं नास्ति। वयं न भविष्यामः चेदपि सर्वं भविष्यति, कदाचित् उत्तमं भविष्यति, एतस्मादपि उत्तमं भविष्यति। तर्हि अस्माभिः एवमेव कार्यभारः स्वीक्रियते। यद् अहमस्मि इति कृत्वा एतत् सर्वं भवति, मम दायित्वं, मयि दायित्वं, मम दायित्वम्, अतः मया एतत् सर्वं साधनीयं भवति। तथा नास्ति, अयं भ्रमः अस्ति। तर्हि अत्र उक्तं विविधेभ्यः कार्येभ्यः यदा भवन्तः मुक्ताः भविष्यन्ति तदानीं ज्ञानस्य आविर्भावः स्वतः भविष्यति। केवलम् एकान्ते स्थित्वा एतस्य ब्रह्मतत्त्वस्य चिन्तनं कर्तव्यं। किन्तु एकान्ते स्थितिः कदा भवति? यदा वयं मुक्ताः भवामः। मनुष्यः सामान्यतया किं विचारयति? अहं वृद्धावस्थायां भगवद्भजनं विधास्यामि। तर्हि तावत् कालपर्यन्तं किं? तर्हि मम पुत्रस्य अध्ययनं, विवाहः, तस्य सन्ततिः, तस्य आजीविका, तस्य योगक्षेम विषये मम दक्षता, निपुणता, मम यद् उत्तरदायित्वमस्ति तस्य परिपालनं, स्वकर्तव्यपालनं, तत्सर्वं न क्रियते चेदपि तत्तु भविष्यति। परमात्मना तस्यापि प्रारब्धं लिखितमस्ति। अस्माभिरेव तस्य प्रारब्धं न लिखित्वा सर्वं करणीयं वर्तते। सः तस्य प्रारब्धं लेखयित्वा एव आगतः अस्ति। विधात्रा तस्यापि प्रारब्धं लिखितमेव अस्ति, तर्हि तदनु भविष्यति। अतः तस्मिन् विषये चिन्ता मास्तु। यदि चिन्ता कर्तव्या अस्ति चेत् आत्मकल्याणस्य चिन्ता कर्तव्या, आत्मज्ञानस्य चिन्ता कर्तव्या।
तर्हि अत्र चिन्तनं कर्तव्यं, तत्रापि उक्तं चिन्ता न कर्तव्या, आत्मज्ञानस्य चिन्तनं कर्तव्यम्। आत्मलाभाय आत्मकल्याणाय अस्माकं प्रवृत्तिः भवतु इति कृत्वा एकं पद्यं स्मरामि। यथा यथा हि पुरुषः कल्याणे कुरुते मनः तथा तथास्य सर्वेऽर्थाः सिद्ध्यन्ते नात्र संशयः। बहु उत्तमः श्लोकः। यथा यथा मनुष्यः कल्याणमार्गे प्रवृत्तः भवति तथा तथा तस्य सर्वेपि अर्थाः अर्थात् सर्वाण्यपि कार्याणि स्वतः एव सिद्धानि भवन्ति। अस्माभिः विचारः कर्तव्यः, यद् मम कल्याणं कर्तव्यमस्ति वा मया कस्यचित् कल्याणं भवति चेत् मया अन्यस्य कल्याणं कर्तव्यमस्ति। कल्याणविषये मनोरथः कर्तव्यः, तत्रापि यत्नः कर्तव्यः इति न, मनोरथः कर्तव्यः। पश्चात् तत्सर्वं स्वतः भविष्यति। मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव। यदा एकवारं दासत्वम् आगच्छति, भक्तत्वम् आगच्छति, भगवदाश्रयः भवति, पश्चात् सर्वं स्वतः भविष्यति। यथा नरसिंह मेहता महोदयस्य हुण्डी परमात्मना स्वतः एव एतत् सर्वं स्वीकृतं। तर्हि तस्य भक्तस्य विषये एवं प्रकारेण सर्वं तत्र निरूपितम् अस्ति। तर्हि अत्र इदमेव कथनं वर्तते यत् अस्माकम् इदम् अस्तित्वं ब्रह्मणि विलीनं भवेत्। केन भविष्यति? तर्हि अत्र ये ध्यान साधना प्रकरणे 10 श्लोकाः निरूपिताः सन्ति, तेषां 10 श्लोकानां श्रवणेन, स्मरणेन, चिन्तनेन, मननेन, निधिध्यासनेन ब्रह्मणि अस्माकम् अस्तित्वं विलीनं भविता। भविष्यति इति न कथयामि, भविता इति कथयामि। अर्थात् निश्चयेन भविष्यति इति भविता। अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांतिः शांतिः शांतिः। ओम।